श्रीगुरुभ्यो नमः। हरिः ओम। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओम समानाधिकवर्जितायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायण। ओम नमः चण्डिकायै। ऋषयौ ऊचुः सौम्य यच्च त्वया प्रोक्तं शौरेर्युद्धं महार्णवे मधुकैटभयो सार्धं पञ्चवर्षसहस्रकं कस्मात्तौ दानवौ जातौ तस्मिन्नेकार्णवे जले महावीर्यौ दुरादर्शौ देवैरपि सुदुर्जयौ कथं तावसुरौ जातौ कथं च हरिणा हतौ तदा चक्ष महाप्राज्ञ चरितं परम अद्भुतम्। श्रोतुकामा वयं सर्वे त्वं वक्ता च बहुश्रुतः दैवाचात्रैव सञ्जातः संयोगश्च तथा वयोः मूर्घेण सह संयोगो विषादपि सुतुर्जरः विज्ञेन सह संयोगः सुधारससमस्मृतः जीवन्ति पशवः सर्वे खादन्ति मेहयन्ति च जानन्ति विषयाकारं व्यवाय सुखमद्भुतं न तेषां सततज्ञानं विवेको न च मोक्षदः पशुभिस्ते समाज्ञेय येषां न श्रवणादरः मृगाद्या पशवः केचिज्जानन्ति श्रवणं सुखम् अश्रोत्रापणिनश्चैव मुमुहुर्नादभानतः पञ्चानामिन्द्रियाणां वै शुभे श्रवणदर्शने श्रवणाद्वस्तुविज्ञानं दर्शनात् चित्तरञ्जनम्। श्रवणं त्रिविधं प्रोक्तं सात्विकं राजसं तथा तामसं च महाभाग सुज्ञोक्तं निश्चयान्वितं सात्विकं वेदशास्त्रादि साहित्यं चैव राजसं तामसं युद्धवार्ता च परदोषप्रकाशनं सात्विकं त्रिविधं प्रोक्तं प्रज्ञावद्भिश्च पंडितैः उत्तमं मध्यमं चैव तथैव अधममित्युत उत्तमं मोक्षफलदं स्वर्गतं मध्यमं तथा अधमं भोगतं प्रोक्तं निर्णीय विदितं बुधैः साहित्यं चैव त्रिविधं स्वीयायां च उत्तमं स्मृतं मध्यमं मध्यमं चापि विद्वेषात् पाण्डवानां तथा ऋभिः अधमं निर्निमित्तं तु विवादे कलहे तथा ततत्र श्रवणं मुख्यं पुराणस्य महामते बुद्धिप्रवर्धनं पुण्यं ततः पापप्रणाशनं तथा ख्याहि महाबुद्धे कथां पौराणिकीं शुभां श्रूतां द्वैपायनात् पूर्वं सर्वार्थस्य प्रसादिनीं सूत उवाच यूयं धन्या महाभाग धन्योऽहं पृथिवीतले येषां श्रवणबुद्धिश्च ममापि कथने किल पुरा चैकार्णवे जाते विलीने भुवन क्रीडमानौ स्थितौ तत्र विचरन्तवितस्ततः तावेकदा महाकायौ क्रीडासक्तौ महार्णवे चिन्तामवापतुश्चित्ते भ्रातराविव संस्थितौ नाकारणं भवेत् कार्यं सर्वत्रैषा परम्परा आधेयं तु विनाधारं न तिष्ठति कथञ्चन आधारधेयभावस्तु भाति नो चित्तगोचरः क्व तिष्ठति जलं चेतं सुखरूपं सुविस्तरं केन सृष्टं कथं जातं मग्ना वा वाञ्छले स्थितौ आवां वा कथमुत्पन्नौ केन वोत्पादिता बुभुभौ पितरौ क्वेति विज्ञानं नास्ति।
कैटभौवाच मधो वा मत्र सलिले स्थातुं शक्तिर्महाबला वर्तते भ्रातरचला कारणं सा हि मे मता तया तदमिदं तोयं तदाधारं च तिष्ठति सा एव परमा देवी कारणं च तथा वयोः एवं विबुध्यमानौ तौ चिन्ताविष्टौ यदासुरौ तदाकाशे श्रुतं ताभ्यां वाग्बीजं सुमनोहरं गृहीतं च ततस्ताभ्यां तस्याभ्यासो दृढकृतः तथा चौदामणि दृष्ट्वा ताभ्यां केचोत्थिता शुभा ताभ्यां विचारितं तत्र मन्त्रोऽयं नात्र संशयः एवं वर्षसहस्रं तु ताभ्यां तप्तं महत्तपः प्रसन्ना परमाशक्तिः जाता सा परमातयोः खिन्नौ तौ दानवौ दृष्ट्वा तपसे कृतनिश्चयौ तयोरनुग्रहार्थाय वाग्वाच अशरीरिणी वरं वां वाञ्छितं दैत्यौ ब्रूतं परमसम्मतं ददामि परितुष्टास्मि युवयो तपसा किल सूत उवाच इति श्रुत्वा तु तां वाणीं दानवावोचतुस्तदा स्वेच्छया मरणं देवी वरं नौ देहि सुव्रते स्वागोवाच वाञ्छितं मरणं दैत्यो भवेद्वां मत्प्रसादतः अजेयौ देवदैत्यैश्च भ्रातरो नात्र संशयः सूत उवाच इति दत्तवरो देव्या दानवो मददर्पितौ चक्रतुः सागरे क्रीडां यादो गणसमन्वितौ कालेन कियता विप्रा दानवाभ्यां यदृच्छया दृष्टप्रजापतिर्ब्रह्मा पद्मासनगतप्रभुः दृष्ट्वा तु मुदितावास्तां युद्धकामौ महाबलौ तमोचतुस्तदा तत्र युद्धं नौ देहि सुव्रत नो चेत् पद्मं परित्यज्य यथेष्टं गच्छमाचिरं यदि त्वं निर्बलश्चासि क्व योग्यं शुभमासनं वीरभोग्यमिदं तानं कातरोऽसि त्यजाशु वै तयोरिति वचः श्रुत्वा चिन्तामाप प्रजापतिः दृष्ट्वा च बलिनौ वीरौ किं करोमीति तापसः चिन्ताविष्टस्तदा तस्थौ चिन्तयन्मनसा तदा इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्रयां संहितायां प्रथमस्कन्धे मधुकैटभयोर्युद्धोद्योगवर्णनं नाम षष्ठोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।